परमसिंहाचार्यनाम्याः कर्पण्णस्वामीनाम्याः विजयलक्ष्मीनाम्याः सनूहवेलाचार्य गुरुवम्मानाम्याः गुरुनाथन सुब्बलक्ष्मीनाम्याः मोट्टयस्वामी मुत्तुलक्ष्मीनाम्याः मुरुगेशन पापानाम्याः परिपूर्णाचार्य वेलम्मानाम्याः गुरुस्वामी नागम्मानाम्याः இது அப்பா லிஸ்ட் முடிஞ்சிருச்சு. ஓகே. அம்மாவோட यजमानस्य देवदेवाभ्यो समस्त मामनात् परमशिवं नाम्याः यजमानस्य पार्वती नाम्याः यजमानस्य मुद्दया पिल्ले नाम्याः पिच्चम्माள் नाम्याः नारायण पिल्ले नाम्याः पिच्चम्माள் नाम्याः विजया पिल्ले नाम्याः वेलाम्माள் नाम्याः गणपति नाम्याः जया नाम्याः गणगणाय नाम्याः नारायण स्वामी सन्मुख पिल्ले पटार पिल्ले और अंजू வைக்கணும்னு நினைக்கிறேன். देवदेवा அஞ்சு தட்லயே இருக்கணும்னு நினைக்கிறேன். இதுவும் அம்மாவுக்கு தான் இவங்களுக்கு தான் यजमानस्य बालमुरुगन्नाम्याः अद्भुतपिल्ले नाम्याः पट्टाम्माள் नाम्याः वसन्तमानस्वामी नाम्याः आर्यप्पनाम्याः विजयापिल्ले सेल्लम्माள் नाम्याः सूर्यापिल्ले वल्लियम्मै नाम्याः मीना नाम्याः बालसुब्रह्मण्यं सुवर्णा नाम्याः गोमती नाम्याः ஒரு அஞ்சு வச்சிருக்கணும். दुर्मरणकर्मणः लोकेश्वर दुर्मरणकर्मणः लोकेश्वर नाम्याः यजमानस्य वेच्यप्पन् लक्ष्मी दुर्मरणकर्मणः यजमानस्य बालसुब्रह्मण्य नाम्याः சிகுடும்